अखिलांडकोटि ब्रह्मांड नायकाय जगद्गुरुनाधीश्वराय तत्वातीताय लोकपालकाय साक्षात् विष्णु अंश स्वरूपाय सकल रक्षकाय रामचंद्र वर्मणे वराय चतुष्टागरपर्यन्तो ब्राह्मणेभ्यः आङ्गीरसयाश्च गौरवन्दयारे प्रवरान्वित गौरवदगोत्रोत्तमस्य कर्मणो नत्रीयं चतुष्टागरपर्यन्तो ब्राह्मणेभ्यः भवतु प्रवरान्वित गौरवदगोत्रोत्तमस्य चतुष्टागरपर्यन्तो ब्राह्मणेभ्यः भवतु अयाश्च गौरवत्रयाविषये पौरान्विता गौरवदगोत्रोत्तरस्य शीतध्वज जनकमहाराजवर्मणः पुत्री अयाश्च गौरवत्रयाविषये पौरान्विता गौरवदगोत्रोत्तमा साक्षात् अखिलाण्डकोटि ब्रह्माण्डनायकीं चतुर्दशभुवनाधीश्वरीं तत्त्वातीतां लोकनायकीं सर्व सौभाग्य प्रदायिनी साक्षात् महालक्ष्मी स्वरूपिणी सीता देवी नामुनी कन्या चपंडी तुभ्यं प्रजासहस्र कर्मभ्यः प्रतिपादयामः जानु महाविष्णु स्वरूपस्य वरस्य उभाभ्यां उभावाहं आवाहनं इदमासनं इदं वा वाद्यं सुवाद्यं इदमर्घ्यम् इदमागमर्घ्यं सकलाराधनेश्वाभनमस्तु राजज्ञा स्वामिनः राजामि ओम स्वाहा यः परिमृत्या सकलविभस्मिस्याय सन्नं पाणिपादौ प्रोक्षति यादिके श्रवन्ते చెప్పండి శ్వశురదత్త ద్వితీయ యజ్ఞోపవీత ధారణం కరిష్యే తత్పరతః కర్మాదౌ రక్షాబంధనం యజ్ఞోపవీత అధిష్టాన దేవతాభ్యः గంధం పరికల్పయామి పుష్పం పరికల్పయామి ధూపం పరికల్పయామి దీపం పరికల్పయామి అమృత నైవేద్యం పరికల్పయామి समस्त सर्वोपचार पूजाः परिकल्पयामि ओम जपति यज्ञोपवीतं परमं पवित्रं प्रजापते सुवर्ण तत्त्वत्पुषमुत्तरीयं स्वकर्मसूत्रं धरते नमोऽस्तु स्वामिने नमः सुवर्णयज्ञोपवीतं ददामि रजतयज्ञोपवीतं राजा रामचंद्र भगवान की पूनल बोल रहा पर सुवर्ण यज्ञोपवीतं తర్వాత రైతు యజ్ఞోపవీతం తర్వాత దానంతో కూడుకున్నటువంటి యజ్ఞోపవీతం